ॐ नमः शिवाय। प्रियेष्वग्निरग्निः प्रियेषु धामसु धामसु प्रियेष्वग्निरग्निः प्रियेषु धामसु प्रियेषु धामसु धामसु प्रियेषु प्रियेषु धामसु कामः कामो धामसु प्रियेषु प्रियेषु धामसु कामः धामसु कामः कामो धामसु धामसु कामो भूतस्य भूतस्य कामो धामसु धामसु कामो भूतस्य धामस्विनि धामसु कामो भूतस्य भूतस्य कामः कामो भूतस्य भव्यस्य भव्यस्य भूतस्य कामः कामो भूतस्य भव्यस्य भूतस्य भव्यस्य भव्यस्य भूतस्य भूतस्य भव्यस्य भव्यस्येति भव्यस्य सम्राळेक एकः सम्राट् सम्राळेको विव्येकः सम्राट् सम्राळेको वि सम्राळिति सम्राट् एको विव्येक एको विराजति राजति व्येक एको विराजति विराजति राजति विविराजति राजतीति राजति